नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्य यः खलु पाठः वर्तते स वर्तते षष्ठः पाठः वाराहमिहिरः। एवञ्च यत् खलु पत्रं वर्तते तद्वर्तते षोडशः पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। मित्राणि, यथा वयं जानीमः यत् कस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति, येषां ज्ञानं विना पाठे रुचिः न भविष्यति। अतः पाठस्यास्य कानिचित् उद्देश्यानि सन्ति, येषां साहाय्येन पाठे रुचिः भविष्यति। तत्र तावत् यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते आचार्यस्य वाराहमिहिराचार्यस्य जीवनपरिचयस्य ज्ञानं भविष्यति। अनेनैव प्रकारेण यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते आचार्यस्य कृतित्वज्ञानं भविष्यति। चेत् यः खलु पाठः पठिष्यति स तु आचार्यस्य अर्थात् वाराहमिहिराचार्यस्य के च सन्ति कृतित्वाः तस्यापि ज्ञाने प्रतिपादनेपि समर्थः भविष्यति। एवमेव यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते वाराहमिहिरस्य त्रिस्कन्धस्य ज्ञानमपि सारल्येन भविष्यति। ततः किं भविष्यति? ततः त्रिस्कन्धेषु अर्थात् सिद्धान्त, संहिता, होरादिषु वर्णविषयस्य ज्ञानं भविष्यति। तथा च वाराहमिहिरस्य ग्रन्थानां परिचयः भविष्यति पाठस्यास्य अध्ययनेन। यः खलु पाठः पठिष्यति स तु वाराहमिहिराचार्येण विरचितग्रन्थानां प्रतिपादने वा तेषां विषयवस्तूनां प्रतिपादनेपि समर्थः भविष्यति। तत्र वाराहमिहिरस्य भाषा ज्योतिषशास्त्रे अवदानञ्च इत्यस्यापि ज्ञानं भविष्यति। एवञ्च एतेषां समेषां विषयाणामपि प्रतिपादने दक्षः कुशलः समर्थो वा भविष्यति। तत्र यथा वयं जानीमः यत् भगवतः सूर्यस्य कृपापात्रम् आचार्यो वाराहमिहिरः प्रथमः आचार्यो वर्तते। यह ज्योतिषशास्त्रं सिद्धांत संहिता होरारूपेण स्पष्टतः वर्णितवान्। आचार्यः अवंतिका क्षेत्रस्य वास्तव्यः आसीत्। अस्य पिता आदित्यदासः आसीत्, यस्मात् वाराहमिहिरः ज्योतिर्ज्ञानं प्राप्तवान्। सूर्यदेवता सः वरं प्राप्य ज्योतिषशास्त्रस्य ग्रन्थान् विरचितवान्। उक्तञ्च बृहज्जातके आचार्य वाराहमिहिरेण आदित्यदासतनयः तदवाप्तबोधः कापित्थके सवित्रिलब्धवरप्रसादः आवन्तिको मुनिमतान्यवलोक्य सम्यग् होरां वराहमिहिरो रुचिराञ्चकार। अनेन प्रकारेण तेन उक्तं यत् ज्योतिषशास्त्रस्य रचना मया कृता। तदनन्तरम् अर्थात् वाराहमिहिरः आदित्यदासस्य तनयः आसीत्। सः तदवाप्तबोधः जनकात् ज्योतिषशास्त्रमधीतवान्। कपित्थके अर्थात् कपित्थ संज्ञके स्थाने वाराहमिहिरः सवित्रिलब्धवरप्रसादः अर्थात् सूर्यात् वरं प्राप्तवान्। आवन्तिकः अवन्तीदेशवासी आचार्यः वाराहमिहिरः मुनिमतान् अवलोक्य पूर्वाचार्याणां मतानि विमृश्य सम्यक् होराशास्त्रं सम्यक् प्रकारेण होराग्रन्थं रुचिराञ्चकार अर्थात् शोभनग्रन्थं प्रणीतवान्। भट्टोत्पलः वाराहमिहिरं मगधदेशीयं कथयति, अन्ये मगं कथयन्ति। चेत् वाराहमिहिराचार्यस्य कृतिविषये यदा विचार्यते तदा इदं स्वरूपं समायाति यत् आचार्यस्य वाराहमिहिरस्य प्रसिद्धाः ग्रन्थाः सन्ति पञ्चसिद्धान्तिका, योगयात्रा, लघुजातकं, बृहज्जातकं, बृहत्संहिता, दैवज्ञवल्लभा प्रभृतयः। आचार्य लोकमणिदहालमहोदयः अन्येषां ग्रन्थानाम् उल्लेखं करोति। जातकार्णवः, समाससंहिता, विवाहपटलः, विवाहखण्डः, ढिकनिकायात्रा, मंडलफलम् एवञ्च पंचपक्षी, दिक्किनीयात्रा, स्वल्पजातकम् एवं तस्य 14 ग्रन्थाः संजाताः। सर्वे ग्रन्थाः एवं सन्ति। पश्यन्तु तावत् वस्तुतः प्रथमं तावत् पंचसिद्धान्तिका, तदनन्तरं बृहत्संहिता, तदनन्तरं जातकार्णवः, तदनन्तरं समाससंहिता,
तदनन्तरं योगयात्रा, तदनन्तरं बृहज्जातकं, तदनन्तरं लघुजातकं, तदनन्तरं विवाहपटलः, तदनन्तरं विवाहखण्डः, तदनन्तरं ढिकनिकयात्रा। अनेन प्रकारेण तत्र सप्तदशग्रन्थानां वर्णनं तदग्रे यथा ग्रहणमण्डलफलं, पञ्चपक्षी, दिक्किनीयात्रा, स्वल्पजातकादयः। अनेनैव प्रकारेण वाराहमिहिरस्य त्रिस्कन्धप्रतिपादने यदि विचारः क्रियते तदा वाराहमिहिरः प्रथमः ज्योतिर्विदो वर्तते, यः ज्योतिषशास्त्रं त्रिस्कन्धेषु सिद्धान्त, संहिता, होरासंज्ञेषु विभक्तवान्। सिद्धान्तपरकौ प्रसिद्धौ ग्रन्थौ पञ्चसिद्धान्तिका, जातकार्णवः। संहितापरकाः ग्रन्थाः बृहत्संहिता, समाससंहिता, योगयात्रा प्रभृतयः सन्ति। अनेनैव प्रकारेण होराशास्त्रस्य प्रतिपादकाः प्रसिद्धाः ग्रन्थाः बृहज्जातकं, लघुजातकादयः सन्ति। एतत् सर्वं पश्यन्तु तावत् क्षेत्रेऽस्मिन् यत् एकस्मिन्नेव वाराहमिहिरस्य चेत् स्कन्धे यदा विचार्यते तदा प्रथमे स्कन्धे सिद्धान्तः, तदनन्तरं संहिता, तदनन्तरं होरा अस्मिन् क्षेत्रे। एवं च अन्यक्षेत्रे तत्र सिद्धान्तपक्षस्य प्रसिद्धग्रन्थौ पञ्चसिद्धान्तिका, जातकार्णवः वर्तेते। अनेनैव प्रकारेण संहितापरकाः प्रसिद्धाः ग्रन्थाः क्षेत्रेऽस्मिन् प्रतिपादितं वर्तते। केन प्रकारेण? तत्र तावत् प्रथमेन बृहत्संहिता, तदनन्तरं समाससंहिता, तदनन्तरं योगयात्रा इत्यादयः। चेद् होरापक्षस्य प्रसिद्धग्रन्थानां विषये यद् विचार्यते तदा बृहज्जातकं, लघुजातकम् इत्यादयः। वस्तुतः सिद्धान्त प्रथमं तावत् क्रमेण विचार्यते। यत् प्रथमं तावत् यः खलु पक्षः वर्तते स वर्तते सिद्धान्तः। तत्र सिद्धान्तस्कन्धे के च विषयाः सन्ति येषां समावेशनं वर्तते सिद्धान्तस्कन्धे। तत्र त्रिस्कन्धेषु प्रथमस्कन्धः सिद्धान्तस्कन्धः वर्तते। स्कन्धेऽस्मिन् सौर, श्रावण, नक्षत्र, चान्द्रादि मासानां वर्णनं वर्तते। अनेनैव प्रकारेण अधिकमासस्य, क्षयमासस्य वर्णनं, तत्र प्रभवादि षष्ठिसंवत्सराणां वर्णनं, वर्ष, दिन, मास, होरादिकानां वर्णनं, तेषाम् अधिपतीनां वर्णनं, छाया, जलयन्त्रादिकैः दृग्गणितस्य प्रतिपादनम्। अनेनैव प्रकारेण सूर्यादिग्रहाणां शीघ्र, मंद, दक्षिण, उत्तर, नीच, उच्चगतीनां प्रतिपादनं वर्तते। अनेनैव प्रकारेण सूर्यचन्द्रयोः ग्रहणस्य विवेचनं, ग्रहाणां समागमवर्णनं, ग्रहयुद्धं, ग्रहाणां कक्षा, पृथिवी, नक्षत्राणां भ्रमणम्। अनेनैव प्रकारेण अक्षांश, लम्बांश, तत्र दिगंश, चापांश, चरखंड, रास्युदय, छाया, नाड़ी, करणप्रभृतीनां विषयाणां विवेचनं प्राप्यते। तत्र गणितज्योतिषविषयम् अधिकृत्य अयं पक्षः प्रतिपादितोऽस्ति पञ्चसिद्धान्तिका प्रमुखग्रन्थोऽस्ति। चेद्यदि संहितास्कन्धस्य यद् विचारः क्रियते तदा अस्मिन् स्कन्धे सूर्यादिग्रहाणां सञ्चाराणां वर्णनं वर्तते। अनेनैव प्रकारेण सञ्चारकाले ग्रहाणां प्रकृतिः, तेषु विकृतिः, प्रमाणबिम्बस्य परिमाण, तत्र परिमाण, वर्ण, किरण, द्युतिसंस्थान, अस्तोदय, मार्ग, मार्गान्तर, वक्रादीनां विवेचनं, नक्षत्रैः सह ग्रहाणां समागमाचारः, नक्षत्रैः कृत कूर्मचक्रस्य देशेषु प्रभावः, सप्तर्षीणां वर्णनं, नक्षत्रव्यूह, ग्रहसिंगारकानां विवेचनम्। एव अनेनैव प्रकारेण वर्षस्य स्वामिग्रहस्य तत्र कः प्रभावः वर्तते अस्यापि वर्णनं, रोहिणी प्रभृति विविधयोगानां वर्णनं, वृष्टिवर्णनं, वृक्षाणां फल पुष्पादिभिः फलज्ञानं, वायु, उल्कापात, दिग्दाहस्य, भूकंपस्य च विवेचनं, संध्या। अनेनैव प्रकारेण गन्धर्वनगर, धूलि, निर्घात, इंद्रधनुष, इंद्रध्वजादीनां लक्षणं, फलकथनञ्च वर्णितम् अस्ति। अनेनैव प्रकारेण स्कन्धेऽस्मिन् तत्र वास्तुसम्बन्धी विषयाः अपि सन्ति। के च सन्ति ते विषयाः? तत्र वास्तुविद्या, अंगविद्या, वापसविद्या, विविधचकानां वर्णनं,
प्रसादलक्षणं प्रतिमालक्षणं वृक्षायुर्वेदः उदकार्गलक्षणं फलवर्णितञ्च उत्पातशान्तिः विविध पशुपक्षीणां वर्णनं पुरुषलक्षणं स्त्रीलक्षणं पीटक चामर दंड शय्यासनादीनां लक्षणं रत्नपरीक्षा राजपुरुषलक्षण प्रभृति विविधाः विषयाः अत्र प्रतिपादिताः सन्ति। अस्मिन्नेव स्कन्धे तत्र समासेन भूगोलस्य विचारः क्रियते यत् भूमौ कीदृशः प्रभावः भविष्यति ग्रहाणां वा तेषां समागमानाम्। अस्य स्कन्धस्य प्रमुखग्रन्थः बृहत्संहिता वर्तते। बृहत्संहितायाम् एतत् सर्वमपि विवेचितं वर्तते। तस्मिन्नपि ग्रहाणां समागमस्य फलानि अनेनैव प्रकारेण ग्रहयुद्धस्य फलानि तत्र समेषां फलानां वर्णनं तत्र समासेन कृतमस्ति। समाससंहितासंज्ञकः ग्रन्थः अधुना उपलब्धो नास्ति चेत् अग्रिमे स्कन्धे यदा विचार्यते यत् फलितज्योतिषस्य कीदृशं स्वरूपं वर्तते तत्र ज्योतिषस्य तृतीयस्कन्धे आचार्यः वाराहमिहिरः 12 राशीनां स्वरूपवर्णनं कृतवान्। अस्मिन् प्रसंगे होरा दृक्काण नवमांश द्वादशांश त्रिशांश प्रभृतीनां वर्णनं राशीनां बलविचारः सूर्यादिग्रहाणां दिग्बलं स्थानबलं कालबलं चेष्टाबलं नैसर्गिकबलञ्च विवेचितवान्। जातकानां प्रसंगे गर्भाधानं जन्मकालं नालवेष्टितं कोशवेष्टितं तत्र यमजानामुत्पत्तिञ्च वर्णितं वर्तते। वस्तुतः जातकस्य जन्म पुनः बालारिष्ट दशा आयुर्दाय अंतर्दशा अष्टकवर्ग आदीनां विचारः प्राप्यते। अस्मिन्नेव स्कन्धे वा फलितस्कन्धे विविधयोगानां वर्णनं यथा आश्रय भाव दृष्टि गति पूर्वजन्म प्रभृतीनां विवेचनं भवति। तत्र तात्कालिक प्रश्नानां विचारः उपनयन चूडाकरण गृहप्रवेशादि गृह्यकर्मणि च विवेचितानि भवन्ति। वस्तुतः फलितज्योतिषे ये के च विषयाः सन्ति तेषां तत्र फलितज्योतिषस्य का उपयोगिता वर्तते मानवजीवने इत्यस्यापि वर्णनम् आचार्य वाराहमिहिरेण स्वग्रन्थे कृतमस्ति। यथा आचार्य वाराहमिहिरेण उक्तं वर्तते यत् ज्योतिषशास्त्रस्य कः उद्देश्यः वर्तते किम् उद्देश्यं वर्तते कथं ज्योतिषशास्त्रस्य निर्माणो भवत् अस्य यथा आचार्य वाराहमिहिरेण उक्तं यत् व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव अर्थात् पूर्वजन्मार्जितानां कर्माणां यानि फलानि भवन्ति तेषां प्रतिपादकं शास्त्रमिदं ज्योतिषशास्त्रं। फलितज्योतिषम् आधारीकृत्य वाराहमिहिरस्य 2 ग्रन्थौ प्रथमं तावत् लघुजातक बृहज्जातकसंज्ञकौ प्राप्यते। अनेनैव प्रकारेण वस्तुतः कतिपय प्रमुखग्रन्थानां परिचयोऽपि अत्र मया व्याख्यायते। त्रिस्कन्धानां विवेचनार्थं वाराहमिहिरः विविधग्रन्थान् लिखितवान्। तेषु कतिपयग्रन्थानां विहगावलोकनम् अत्र मया समुपस्थाप्यते। यथा प्रथमं तावत् पंचसिद्धान्तिका प्रसंगे यदा विचार्यते तदा ग्रन्थोऽयम् 18 अध्यायेषु विभक्तोऽस्ति। तेषां परिचयः एवमस्ति पश्यन्तु तावत् आलेख्येऽस्मिन्। वस्तुतः पंचसिद्धान्तिका प्रथमः अध्यायः करणावतारः तत्र 25 श्लोकाः सन्ति। अनेनैव प्रकारेण द्वितीयः अध्यायः वर्तते नक्षत्रादिच्छेदः तस्मिन् अध्याये 13 श्लोकाः सन्ति। अस्मिन्नेव क्रमे तत्र तृतीयः अध्यायः वर्तते स वर्तते पौलिशसिद्धान्तः तस्मिन् 37 श्लोकाः सन्ति। अनेनैव प्रकारेण चतुर्थः अध्यायोऽपि वर्तते स तु करणाध्यायाख्यः तस्मिन् 58 श्लोकाः सन्ति। अस्मिन्नेव क्रमे चेत् पंचम अध्याये यदा विचार्यते तस्य स तु शशिदर्शननामाख्यम्। अस्मिन् अध्याये 10 श्लोकाः सन्ति। षष्ठे अध्याये 14 श्लोकाः सन्ति। षष्ठः अध्यायः चन्द्रग्रहणं नामाख्यम्। ततः सप्तमः अध्यायः पौलिशमतस्य
सूर्यग्रहणं तस्मिन् अध्याये 6 श्लोकाः सन्ति। तदनन्तरम् 8मः अध्यायः रोमकानुसारं सूर्यग्रहणं तस्मिन् अध्याये 18 श्लोकाः सन्ति। अनेनैव प्रकारेण 9मः अध्यायः वर्तते, तद् वर्तते सूर्यसिद्धान्तानुसारं सूर्यग्रहणनामाख्यम्। अनेनैव प्रकारेण अस्मिन् अध्याये 20 श्लोकाः सन्ति। ततः 10मः अध्यायः, तस्मिन् 10मे अध्याये चन्द्रग्रहणस्य वर्णनं वर्तते, तस्मिन् अध्याये 7 श्लोकाः सन्ति। पुनः 11 अध्यायः अनुवर्णनं 6 श्लोकाः सन्ति। 12 अध्यायः पितामहसिद्धान्तः 5 श्लोकाः सन्ति। अस्मिन्नेव क्रमे 13 अध्यायः त्रैलोक्यसंस्थानम्, अस्मिन्नेव स्कन्धे वा अस्मिन्नेव अध्याये भूगोलसंस्थानस्य वर्णनं वर्तते। अर्थात् ग्रहाः केन प्रकारेण आकाशे भ्रमन्ति, तत्र नक्षत्राणां कीदृशी स्थितिः वर्तते, कथं भूमेः स्थितिः वर्तते, भूरिदं कथं तत्र आकाशे सञ्चरति चलति च। अनेनैव प्रकारेण सूर्यादिग्रहाणां मण्डलादीनां वर्णनं, कथम येषां प्रभावः भूमौ पतति, अस्यापि वर्णनम् अस्मिन्नेव अध्याये वर्तते। ततः 14 अध्यायः, अस्मिन् अध्याये छेद्यक विषयिणी चर्चा वर्तते। वस्तुतः किं नाम छेदकः यदा विचार्यते तदा छिद्यते भिद्यते गोलविषयकाः संशयाः अनेन स छेदकः, अर्थात येन माध्यमेन गोलोत्पन्न संशयादीनां छेदनं भेदनं निस्तारणं वा भवति तद्वर्तते छेद्यकयन्त्रम्। अस्मिन् अध्याये 41 श्लोकाः सन्ति। तदनन्तरं यदा विचार्यते स वर्तते 15 अध्यायः। 15 अध्याये तत्तु ज्योतिषोपनिषदाख्यः। अस्मिन् अध्याये 29 श्लोकाः सन्ति। ततः वर्तते 16 अध्यायः। 16 अध्याये 11 श्लोकाः सन्ति। स वर्तते सूर्यसिद्धान्तस्य मध्यमा गतिः। अनेनैव प्रकारेण 17 अध्यायः वर्तते। 17 अध्याये 14 श्लोकाः सन्ति। 17 अध्यायः ताराग्रहस्फुटीकरणं नामाख्यः। ततः वर्तते 18 अध्यायः। स वर्तते पौलिससिद्धान्तस्य ताराग्रहनामाख्यः। अस्मिन् अध्याये 81 श्लोकाः सन्ति। अधुना तत्र फलिते ये ग्रन्थाः सन्ति तेषामपि विवेचनं मया अत्र क्रियते। तत्र प्रथमं तावत् यः खलु प्रसिद्धः जगतविदितः ग्रन्थः वर्तते स वर्तते लघुजातकग्रन्थः। ग्रन्थोऽयं 16 अध्यायेषु विभक्तोऽस्ति। चेत् सारल्येन वा समासेन अध्ययनं क्रियते ग्राफ इत्यादि माध्यमेन तत्र पश्यन्तु तावत् लघुजातके प्रथमः अध्यायः वर्तते राशिप्रभेदाध्यायः। यः खलु अपरः अध्यायः वर्तते ग्रहभेदाध्यायः, ग्रहमैत्रीविवेकाध्यायः, ग्रहस्वरूपाध्यायः, गर्भाधानाध्यायः, सूतिका अध्यायः, अरिष्टाध्यायः, अरिष्टभंगाध्यायः, आयुर्दायाध्यायः, दशान्तर्दशाध्यायः, सूर्यादिग्रहाणां निरूपणं, प्रकीर्णाध्यायः, नाभसंयोगाध्यायः, स्त्रीजातकाध्यायः, निर्याणाध्यायः, नष्टजातकाध्यायः। तत्र प्रथमे अध्याये ग्रहाणाम् अपि राशीणां स्वरूपस्य वर्णनं वर्तते। अनेनैव प्रकारेण अग्रिमे अध्याये तत्र केन प्रकारेण गर्भाधानं भवेत्, गर्भाधानस्य कीदृशं स्वरूपं वर्तते तस्यापि वर्णनं वर्तते। अग्रिमे अध्याये ग्रहमैत्रीविवेकाध्यायः वर्तते। ग्रहमैत्रीविवेकाध्याये ग्रहमित्रतासम्बन्धी विषयाणां निरूपणं वर्तते। अर्थात् शत्रुः मन्दसितौ समश्च सस्यो मित्राणि शेषारवे तीक्ष्णांशोर्हिमरश्मिजश्च सुहृदौ शेषा समासीत् गो इत्यादि श्लोकमाध्यमेन तत्र ग्रहाणां मित्रता कीदृशी वर्तते अस्यापि वर्णनं तस्मिन्नेव अध्याये वर्तते। पुनश्च ग्रहस्वरूपाध्याये अर्थात् ग्रहाणां कीदृशं स्वरूपं वर्तते तस्य कः प्रभावः भवति भूमौ अस्यापि वर्णनं ग्रहस्वरूपाध्याये एव वर्तते। गर्भाधानाध्यायः अर्थात् आधानाध्यायः कस्मिन् लग्ने वा कस्मिन् मासे गर्भाधानं कर्तव्यं, तदनन्तरं कदा सः भविष्यति प्रसवः तस्यापि वर्णनं वर्तते। अनेनैव प्रकारेण विविध विषयमाध्यमेन प्रचुरोऽयं ग्रन्थः। तदनन्तरं
बृहज्जातकस्य सम्बन्धे यदा विचार्यते तदा ग्रन्थोऽयम् अष्टाविंशति अध्यायेषु नवधिकचतुःशतश्लोकेषु रचितोऽस्ति। ते अध्यायाः सन्ति राशिप्रभेदाध्यायः, ग्रहभेदाध्यायः, व्योनिजन्माध्यायः, निषेकाध्यायः, श्रुतिकाध्यायः, अरिष्टाध्यायः, दशान्तरदशाध्यायः, अष्टवर्गाध्यायः, कर्मजीवाध्यायः, नामसंयोगाध्यायः, चंद्रयोगाध्यायः, प्रव्रज्यायोगाध्यायः, राशिशीलाध्यायः, भावफलाध्यायः, आश्रययोगाध्यायः, प्रकीर्णाध्यायः, अनिष्टाध्यायः, स्त्रीजातकाध्यायः, नैर्याणिकाध्यायः, नष्टजातकाध्यायः, दृष्काणाध्यायश्च। एतेषु अध्यायेषु पूर्वग्रन्थवदेव तत्र विषयाणां स्वस्वनामसदृशाः वर्णनं वर्तते। एवं बृहज्जातकग्रन्थः लघुजातकस्य बृहद्रूपग्रन्थः वर्तते। ततः अग्रिमे पंक्तौ अत्र बृहत्संहिता विषये अत्र किञ्चित् मया समासेन उपस्थाप्यते। वस्तुतः ज्योतिषस्य संहितास्कन्धस्य प्रतिपादकोऽयं ग्रन्थः 7+100 अध्यायेषु विवेचितो वर्तते। तत्र विषयानुसारम् अध्यायाः सन्ति। यथा उपनयनाध्यायः। अस्मिन् अध्याये ग्रन्थस्य प्रयोजनं मुख्यतया वर्णितं वर्तते। अर्थात् ग्रन्थस्य किं प्रयोजनं वर्तते, ग्रन्थस्य अध्ययनेन को लाभः भविष्यति, केन प्रकारेण संहितास्कन्धस्य ज्ञानं करणीयम्, एतेषां विषयाणामपि वर्णनम् अस्मिन्नेव अध्याये वर्तते। तदग्रिमे अध्याये सांवत्सरसूत्राध्यायः वर्तते। अर्थात् दैवज्ञानां परिचर्चा अत्र वर्तते। अर्थात् दैवज्ञः कीदृशः भवेत्, तस्य किं लक्षणं वर्तते इत्यादिकानां समेषां विषयाणां वर्णनं वर्तते। पुनश्च अग्रिमे अध्याये आदित्यचाराध्यायः वर्तते। तदनन्तरे चन्द्राध्यायः वर्तते। तदनन्तरं राहुध्यायः वर्तते। तदनन्तरं भौमचाराध्यायः वर्तते। तदनन्तरं बुधचाराध्यायः वर्तते। एवञ्च बृहस्पति शुक्र शनैश्चर राहु केतु इत्यादीनां चाराध्यायः वर्तते। पुनश्च नक्षत्राणामपि चाराध्यायानां वर्णनं वर्तते। यथा अगस्त्यचाराध्यायः, तदनन्तरं सप्तर्षिचाराध्यायश्च। चेत् एतेषां चारेण वा गतिवशात् यानि फलानि भवन्ति तेषामपि वर्णनम् अस्मिन्नेव अध्याये वर्तते। तत्र नक्षत्रपरकाः अध्यायाः 14-15 अध्यायाः सन्ति। यथा कूर्मविभागाध्यायः, नक्षत्रव्यूहाध्यायश्च। वस्तुतः ग्रहान् अधिकृत्य अध्यायाः सन्ति 16 अध्यायतः 20 अध्यायपर्यन्तं। तत्र ग्रहभक्तियोगाध्यायः, ग्रहयुद्धाध्यायः, शशिग्रहसमागमाध्यायः, वर्षफलाध्यायः, ग्रहवर्णफलाध्यायश्च। अनेनैव प्रकारेण तत्र गर्भप्रकाः ये अध्यायाः सन्ति ते सन्ति 21 अध्यायतः 22 अध्यायपर्यन्तं। वस्तुतः गर्भलक्षणाध्यायः, गर्भधारणाध्यायश्च। अर्थात् मेघः केन प्रकारेण गर्भस्य धारणं करोति, कानि लक्षणानि सन्ति येषां माध्यमेन मेघस्य गर्भधारणस्य प्रतिपादनं सारल्येन भवेत्, एतेषां विषयाणामपि वर्णनम् अस्मिन्नेव अध्याये वर्तते। ततः वर्तते प्रवर्षणाध्यायः। वस्तुतः अध्यायेऽस्मिन् वृष्टिपरकं चिन्तनं प्राप्यते। अर्थात् शुभवृष्टिः कथं भवेत्, केन प्रकारेण तत्र वृष्टेः किं लक्षणं वर्तते, का वृष्टिः स तु धान्यानां कृते शुभदा भविष्यति, एतेषां विविधविषयाणामपि वर्णनम् अस्मिन्नेव अध्याये वर्तते। तत्र विविधयोगाः सन्ति 24 अध्यायतः 26 अध्यायपर्यन्तं। तत्र रोहिणीयोगाध्यायः, स्वातियोगाध्यायः, आषाढीयोगाध्यायश्च। अस्मिन्नेव क्रमे विविधविषयेषु अध्यायाः सन्ति। अर्थात् 27 अध्यायपर्यन्तं 27 अध्यायतः 29 अध्यायपर्यन्तं। तत्र वातचक्राध्यायः, सद्योवर्षणाध्यायः, कुसुमलताध्यायश्च। तत्र विविधलक्षणनामाध्यायोपि सन्ति। ते सन्ति 30 अध्यायतः 29 अध्यायपर्यन्तं। यथा संध्यालक्षणाध्यायः, दिग्दाहलक्षणाध्यायः, भूकंप, उल्का, परिवेश, इंद्रधनुष, गंधर्वनगर
तत्र प्रतिसूर्य रजोलक्षण निर्घातादि लक्षणाध्यायः एतेषां समेषां प्राकृतिक उत्पातादीनां वर्णनम् अस्मिन्नेव अध्याये वर्तते। अनेन अध्यायेन वा अध्यायस्य अध्ययनेन यः खलु अध्ययनं करिष्यति अस्य अध्यायस्य स तु प्राकृतिकोत्पात अर्थात नेचुरल डिजास्टर इत्यस्यापि प्रतिपादने समर्थः भविष्यति। तत्र विविध विषयकाः अन्ये अध्यायाः अपि सन्ति। तत्र सस्यजातकाध्यायः, द्रव्यनिश्चयाध्यायः अर्थात भूमौ द्रव्याणि वर्तन्ते न वा चेद् वर्तते तर्हि के सन्ति एतेषां विषयाणां वर्णनं द्रव्यनिश्चयाध्याये वर्तते। ततः वर्तते अर्धकाण्डाध्यायः, तदनन्तरम् इन्द्रध्वजसम्पदाध्यायः, तदनन्तरं निराजनाध्यायः, तदनन्तरं खञ्जनलक्षणाध्यायः अर्थात केन प्रकारेण चेत् खगाः कलरवं कुर्वन्ति तर्हि तस्य किं फलं भविष्यति अर्थात पक्षिणां रववशात् वा ध्वनिवशात् फलानां प्रतिपादनम् अस्मिन्नेव अध्याये वर्तते। ततः वर्तते उत्पाताध्यायः, तदनन्तरं मयूरचित्रकाध्यायः, तदनन्तरं पुष्यस्नानाध्यायः, पट्टलक्षणाध्यायः, खड्गलक्षणाध्यायः, अंगविद्याध्यायः। अयम् अध्यायः तत्तु अंगविद्या एव सम्बद्धोऽस्ति अर्थात चेत् कस्य नासिकायाः स्वरूपं कीदृशं वर्तते तस्य किं फलं भविष्यति वा नासिका कथं भवेत्, ओष्ठः कथं भवेत्, हस्तौ कथं भवेत् इत्यादिकानां विविधविषयाणां वा एतेषाम् आधारीकृत्य तत्र फलानां प्रतिपादनम् अस्मिन्नेव अध्याये वर्तते। तदनन्तरं वर्तते पीटकलक्षणाध्यायः। अस्मिन् ग्रन्थे वास्तुशास्त्रेण सम्बद्धाः अन्ये विषयैश्च सम्बद्धाः अध्यायाः सन्ति। ते सन्ति तत्र त्रयोधिकपञ्चाशत् अध्यायतः 60 अध्यायपर्यन्तं। वस्तुतः वास्तुविद्याध्यायः, दकारकलाध्यायः, अनेनैव प्रकारेण वृक्षायुर्वेदाध्यायः, प्रसादलक्षणं, वज्रलेपनाध्यायः, प्रतिमालक्षणं, वनसंप्रवेशाध्यायः, प्रतिमा प्रतिष्ठापनाध्यायः। तत्र यः खलु वास्तुविद्याध्यायः वर्तते अस्मिन् अध्याये वास्तुविद्यासम्बन्धी विषयाः सन्ति। तदनन्तरं यः खलु वृक्षायुर्वेदाध्यायः सन्ति, यथा वयं जानीमः यत् वृक्षाः सन्ति औषधिरूपेण भूमौ, तत्र तेषां वृक्षाणां केन प्रकारेण प्रयोगः कर्तव्यम् इत्यादिकानां विविधविषयाणां वर्णनमपि अस्मिन्नेव अध्याये वर्तते। ततः यः खलु प्रसादलक्षणाध्यायः वर्तते तस्मिन्नेव प्रसादस्य लक्षणं तेषां निर्माणविधिः अपि वर्णितं वर्तते। ततः यः खलु वज्रलेपाध्यायः वर्तते अनेनैव प्रकारेण एतेषां प्रतिपादनम् अस्मिन् ग्रन्थे वर्तते। पश्यन्तु तावत् अग्रे विविधपशुपक्षिणां लक्षणाध्यायः वर्तते। स वर्तते 61 अध्यायतः 67 अध्यायपर्यन्तं। तत्र गोललक्षणाध्यायः, अश्वलक्षणाध्यायः, एवं च कुक्कुटलक्षणाध्यायः, कुर्मलक्षणाध्यायः, छागलक्षणाध्यायः, अश्वलक्षणाध्यायः, हस्तिलक्षणाध्यायश्च। वस्तुतः एषु अध्यायेषु विविधपशूनां कानि कानि लक्षणानि भवन्ति, शुभाशुभलक्षणानि भवन्ति चेत् गो भवेत् तर्हि कथं भवेत्, महिषा भवेत् तर्हि गृहे महिषा कथं भवेत्, कस्य महिषस्य पालनं कर्तव्यं कस्य न कर्तव्यम् इत्यादिकानां विविधविषयाणां विशदविवेचनं वर्तते अध्यायेऽस्मिन्। तदनन्तरं पुरुषलक्षणपरकाध्यायाः सन्ति 68 अध्यायः, 69 अध्यायः। अनेनैव प्रकारेण स्त्रीविषयकाः अध्यायाः सन्ति 70 अध्यायतः 78 अध्यायपर्यन्तं। तदनन्तरम् अनेनैव प्रकारेण पश्यन्तु तावत् अग्रिम चार्टे वा चार्ट माध्यमेन तत्र स्त्रीलक्षणाध्यायः, वस्त्रछेदनाध्यायः, चामरलक्षणाध्यायः, छत्रलक्षणाध्यायः इत्यनेन प्रकारेण 78 अध्यायपर्यन्तं तत्र स्त्रीसमासयोगाध्यायोऽपि वर्णितं वर्तते। अनेनैव प्रकारेण अग्रिमे यदा विचार्यते तदा शय्यासनरत्नविषयकाः अध्यायाः सन्ति। तत्र 79 अध्यायतः 83 अध्यायपर्यन्तं। पश्यन्तु तावत् अग्रिमचार्टे अस्मिन् अध्याये वा अग्रिमे चार्टे तत्र विविधविषयाणामपि वर्णनं वर्तते। एवमेव अतः
अत्र समासेन मया समुपस्थापनं क्रियते। शुभाशुभ शकुनाध्यायः वा शुभाशुभ शकुनपरकाः अध्यायाः तत्र चतुः अधिकम् अशीति अध्यायतः पंचनवति अध्यायपर्यन्तं तत्र विविधविषयाणाम् अपि वर्णनं वर्तते। अर्थात् दीपस्य किं लक्षणं भवेत्, तत्र दन्तकाष्ठस्य किं लक्षणं भवेत्, शकुनस्य किं स्वरूपं भवति। अनेनैव प्रकारेण पंचनवति अध्यायपर्यन्तं बायसविरुताध्यायस्य वर्णनं वर्तते। एवमेव शकुनोत्तराध्यायः वर्तते। तत्र नक्षत्र तिथि करणादिभिः सम्बद्धाः अध्यायाः सन्ति। अनेनैव प्रकारेण 7+100 अध्यायाः ग्रन्थेऽस्मिन् वर्णिताः सन्ति। पश्यन्तु तावत् अग्रिमचार्टे कीदृशं स्वरूपं भवति अध्यायस्य। एवमेव बृहत्संहितायां विविधविषयाः अर्थात् 7+100 अध्यायाः वर्णिताः सन्ति। तत्र विविधविषयाणां प्रतिपादनम् अपि वर्तते। तत्र यः खलु 100 अध्यायः वर्तते स वर्तते शास्त्रानुक्रमाध्यायः। अस्मिन्नेव अध्याये ग्रन्थस्य परिपूर्तिः भवति। तत्र स्त्रीप्रशंसा प्रकरणे अयं श्लोकः लोके अतीव प्रसिद्धोऽस्ति। ब्रह्मणा पादतो मेध्या गावो मेध्याश्च पृष्ठतः अश्वजा मुखतो मेध्या स्त्रियो मेध्या तु सर्वतः। अनेन प्रकारेण तत्र बृहत्संहितायां विविधविषयाणां वर्णनं वर्तते। तत्र भाषा साहित्यश्च तस्मिन्नेव अतीव प्राचुर्येण अस्मिन्नेव ग्रन्थे प्राप्यते। तत्र छन्दसां वैशिष्ट्यमपि वर्तते। एवमेव वाराहमिहिरस्य कवित्वं भाषागतसमृद्धिः अपि सारल्येन प्रतिभाति। अनेनैव प्रकारेण पश्यन्तु तावत् अग्रे कीदृशं स्वरूपं वर्तते अध्यायस्य। तत्र गोचरफलैः सह अस्मिन्नेव क्रमे छन्दसां लक्षणमपि प्रतिपादितं वर्तते। अर्थात् कुजे विजातः प्रथमे द्वितीये नरेन्द्रपीडा कलहादितोषै भृशं च पित्ता नलचौररोगैः रूपेन्द्रवज्रप्रतिमोऽपि यः स्यात्। अनेन प्रकारेण तत्र विविधविषयाणां वर्णनम् अस्मिन्नेव अध्याये ग्रन्थे वा वर्तते। अनेन प्रकारेण ग्रन्थस्य परिपूर्तिः भवति च। ततः चेत् सारांशिकारूपेण ग्रन्थस्यास्य अध्ययनं क्रियते। का वर्तते ग्रन्थस्यास्य सारांशिका, केन प्रकारेण अस्य परिपूर्तिर्भवति चेद्यदि विचार्यते तदा ग्रन्थोऽयं 7+100 अध्यायेषु वर्णितोऽस्ति। अनेनैव प्रकारेण अस्मिन् ग्रन्थे विविधविषयाणां वर्णनं साहित्यस्य प्रचुरत्वं भजते। अनेनैव प्रकारेण तत्र विविध समागमादीनां लक्षणानि अपि प्रतिपादितानि सन्ति। अनेनैव प्रकारेण तत्र विविधविषयाणाम् उत्पात मेघादीनां लक्षणं, तत्र नेचुरल डिजास्टर इत्यादीनां समेषां विषयाणामपि प्रतिपादनम् अस्मिन्नेव ग्रन्थे वर्तते। अतः अनेन प्रकारेण पाठस्यास्य परिपूर्तिर्भवति इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।